सर्वेभ्यः नमो नमः। प्रिय विद्यार्थिनः, अद्य वयं लघुसिद्धान्तकौमुद्यां यत् पूर्वकृदन्तप्रकरणमस्ति तत् पठामः। पूर्वकृदन्तप्रकरणस्य प्रथमं सूत्रमस्ति णौल् त्रिचौ। एकमेव पदमस्ति एतत् णौल् त्रिचौ। इतरेतर द्वन्द्व समासयुक्तं पदमस्ति। अत्र णौल् च त्रिच् च णौल् त्रिचौ इति विग्रहः भविष्यति। एतत् सूत्रम् अष्टाध्यायी ग्रन्थस्य तृतीयाध्यायस्य प्रथमपादस्य 33 सूत्रं वर्तते। णौल् त्रिच् इति कार्यं करोति, णौल् प्रत्ययं करोति, त्रिच् प्रत्ययं च करोति, अतः विधि अर्थात कार्यम्। एतस्य सूत्रस्य अर्थः अस्ति धातोरेतौ स्तः। धात्वधिकारे पठितः। धातोः एतौ स्तः। एतौ इत्युक्ते णौल् त्रिचौ। धातो अर्थात धातोः पश्चात णौल् प्रत्यय पुनः त्रिच् प्रत्यय द्वौ अपि प्रत्ययौ भवतः। कर्तरीकृत इति कर्तृर्थे एकं सूत्रम् अस्माभिः कृत्य प्रक्रियायां पठितं। कर्तरीकृत तदनुसारं कृत् प्रत्यया कर्तरी भवन्ति। नीचे पश्यन्तु। णौल् त्रिचौ इत्यस्मिन् सूत्रे धातो इति सूत्रस्य अधिकारः समायाति। एवं च कर्तरीकृत इति सूत्रनिर्देशेन कर्तृर्थे कृत् प्रत्ययानां विधानवशात् कर्तृर्थे कृत् प्रत्ययानां विधान कारणात् सूत्रार्थो भविष्यति धातोः णौल् त्रिचौ इत्येतौ प्रत्ययौ स्तः। स्तः कस्मिन् अर्थे? कर्तृर्थे। तो एकः तु प्रश्नः भवति कस्मिन् अर्थे भवतः? णौल् कर्तृर्थे भवतः। णौल् त्रिचौ इति प्रत्ययौ कस्मिन् अर्थे भवतः? कर्तृर्थे। कस्मात् भवतः णौल् त्रिचौ इत्येतौ प्रत्ययौ कस्मात् भवतः? उत्तरमस्ति धातोः। णौल् इत्यत्र णकारानुबन्धः वृद्धिकरणार्थे अस्ति, वृद्ध्यर्थः। लकारानुबन्धश्च लित् स्वरार्थे अस्ति। णौल् लकारस्य संज्ञा अस्ति लित् स्वरार्थः। त्रिचः चकारे संज्ञकत्वेन त्रिच् प्रत्ययस्य चकार इत्संज्ञकत्वेन इत्संज्ञकरणेन त्रिन् त्रिचोः सामान्येन ग्रहणं भवति। यतोहि त्रिन् मध्येपि त्रि एव शेषः भवति, त्रिच् इत्यत्रापि त्रि इत्येव शेषः भवति। अतः त्रिन् प्रत्ययस्य त्रिच् प्रत्ययस्य उभयोः अपि ग्रहणं स्यात्। अन्यथा निरनुबन्धक ग्रहणे तु यदि अनुबन्ध ग्रहणं न क्रियते चेत् तु सानुबन्धकस्य ग्रहणम् इति परिभाषा अस्ति। एतत् सूत्रमपि
विधि सूत्रमस्ति। यु स्थाने अन वो स्थाने अक इति विधिं करोति, अतः विधि सूत्रम। सूत्रस्य अर्थः लिखितः अस्ति यु वु एतयोः अनाकौ स्त। यु वु एतयोः द्वयोः अपि क्रमशः अन अक अनाकौ, अनश्च अकश्च अनाकौ स्त भवतः। यु इत्यस्य उदाहरणं वर्तते कारकः। भवन्तः पश्यन्तु नीचे। कारकः इति सिद्धिं कुर्मः। द्वितीयं त्रिच् इत्यस्य उदाहरणमस्ति कर्ता। णवुल् इत्यस्य उदाहरणं कारकः। कारकं साधयामः। डुक्रीयकरणे इत्यस्मात् धातोः णवुल् त्रिचौ इति सूत्रेण कर्तृकर्त इति कर्तृर्थे णवुल् प्रत्यये अनुबंध लोपे क्री वु इति जाते इति स्थितौ युवोरनाकौ इति सूत्रेण वु इत्यस्य स्थाने अक इत्यादेशे क्री अक। अत्र णवुल् इत्यत्र णकार संज्ञके आसीत्, वृद्ध्यर्थ है, तो अचोयणिति इति सूत्रेण क्री इति इत्यत्र ऋकारस्य आकारे वृद्धौ उरणरपरः इति रपरत्वे कै आर अक कारक। सूत्रेण रेफस्य विसर्गे कारकः इति रूपं सिद्धम्। त्रिच् प्रत्ययस्य उदाहरण रूपेण अत्र अस्ति कर्ता। इत्यत्रापि धातु अस्ति डुक्रीयकरणे। पूर्वप्रकरणेपि अस्माभिः चर्चा कृता यत् डुक्रीयकरणे इत्यत्र यकारस्य हलन्त्यं द्वारा संज्ञा भवति, डु इत्यस्य आदिरीय टुडवय द्वारा संज्ञा भवति, तस्य लोपः द्वारा द्वयोपि इत्संज्ञकयो लोपः है। क्री एव शेषः भवति। तो डुक्रीय इत्यस्मात् धातोः णवुल् त्रिचौ इति सूत्रेण कर्तृर्थे त्रिच् प्रत्यये अनुबंध लोपे क्री त्रि इति जाते। आर्धधातुकं शेष इति सूत्रेण त्रि इत्यस्य आर्धधातुक संज्ञायां सार्वधातुक आर्धधातुकयो इति सूत्रेण क्री इत्यत्र रि इत्यस्य अनंगादेशस्य अनुबंधलोप करणेन अन इति शेषः भवति। अ हलन्त अकारंगकारो इत्संज्ञकौ स्थे अनंगादेशे। अनुबंधलोप पश्चात स्थिति भवति कर्तन से। इदानीम् अप्त्रिन् त्रिच् स्वस्त्री नप्त्री नेष्ट्री त्वष्टी क्षत्री होत्री पोत्री प्रशास्त्रीणाम् इत्यादिना सूत्रेण उपधा दीर्घे। उपधा अस्ति नकारात् पूर्ववर्ती अकार है, तो अकारस्य स्थाने आकारः दीर्घः भविष्यति। कर्तान् से स्थिति भवति। इत्यवस्थायां हलङ्ग्याभ्यो दीर्घासुतिस्य पृक्तं हल।
हलन्ता एतत् सूत्रं कार्यं करोति। हलन्तात् नियन्तात् आबन्तात् च परस्य सुतीसि इत्येतत् अप्रिक्तं हल लुप्यते। तो अत्र पश्यन्तु, हलन्त पश्चात् हलन्त नकारात् परं से अस्ति सु इत्यस्य, और कीदृशे अस्ति? अप्रिक्त संज्ञके अस्ति। अप्रिक्त संज्ञा भवति अप्रिक्त एकाल प्रत्ययः। एकाल प्रत्ययः अप्रिक्त संज्ञके भवति। तो सु इति एकाल प्रत्यय अस्ति, इदानीम् उकार लोप पश्चात् से, तो हलन्त नकार पश्चात् सु इति अप्रिक्त संज्ञकस्य लोपः भविष्यति। नैलोपः इदानीं स्थितिः अस्ति कर्तान्, नैलोपः प्रातिपदिकान्तस्य इति नैलोपे कर्ता इति रूपं सिद्धम्। अग्रे सूत्रं वर्तते नन्दीग्रही पचादिभ्यो ल्युणिन्यच। नन्दीग्रही पचादिभ्यो ल्युणिन्यच। अत्र नन्दीग्रही पचादिभ्यः एकं पदं, ल्युणिन्यच द्वितीयं पदम्। यदि समासं पश्यामः तो नन्दिश्च ग्रहिश्च पच्च, नन्दीग्रही पच, तेभ्य नन्दीग्रही पचादिभ्यः। अग्रे नन्दीग्रही पच आदिर येषां ते नन्दीग्रही पचादयः, अर्थात बहुव्रीहि अस्ति। द्वंद्व गर्भित बहुव्रीहि समासे अस्ति यत्र प्रथम पदे संबंधः भवति, प्रत्येक पदेर सह संबंधः भवति इति सिद्धान्तम् आश्रित्य द्वन्द्वान्ते श्रूयमाणस्य आदिपदस्य प्रत्येकं सह संबंधो भवति। अतः भ्य भवति णिनि प्रत्यय, धातुभ्य भवति णिनि प्रत्यय, ग्रह्यादि गण धातुभ्य भवति णिनि प्रत्यय। इन शेष भवति अत्र णित नकारः संज्ञके अस्ति वृद्ध्यर्थम्। पचादि गणस्य धातुभ्य भवति अच् प्रत्यय, एवं क्रमशः भवति। तो प्रत्ययत्रयम् एतेन सूत्रेण क्रियते। तो प्रत्यय विधानं करोति यत् विधि सूत्रमस्ति। नन्द्यादि गणस्य उदाहरणमस्ति नन्दयतीति नन्दनः। द्वितीयम् उदाहरणमस्ति जनम् अर्दयतीति जनार्दनः। लुनातीति लवणः। एतानि त्रीणि उदाहरणानि नन्द्यादि गणस्य सन्ति। एषु त्रिषु अपि ल्यु प्रत्यय भविष्यति। ल्यु मध्ये युकारः शेषः, युवोर्नाकौ द्वारा अनादेशः भविष्यति। ग्रह्यादि गणस्य उदाहरणद्वयमस्ति, उदाहरणत्रयमस्ति यत्र ग्राही, स्थायी, मंत्री। और पचादि गणस्य पचः इति उदाहरणं दत्ते अस्ति। पचादि गणः आकृति गणः अस्ति, अतः अन्य उदाहरणानि अपि भवितुं शक्नुवन्ति। अस्तु, इदानीं वयम् उदाहरणानि साधयामः। नन्दनः, अत्र टुनदि समृद्धौ धातु अस्ति। नन्दयति इति अर्थे, अर्थात आनंदितं करोति, प्रसन्नं करोति इति अर्थे टुनदि समृद्धौ इत्यस्मात् धातोः अनुबन्धलोपकरणेन इदितो नुम धातु इति सूत्रेण नुमागमे अनुबन्धलोपे नन्द इति शेषः भवति। नन्द इत्यवस्थायां हेतुमति च इति सूत्रेण णिच् प्रत्यय अनुबन्धलोपे नन्दी इति भवति। नन्द इ।
नंदीग्रही पचादिभ्यो लुनिन्यच इति सूत्रेण ल्यू प्रत्यय अनुबंधलोपे नंदी यू इति दशा भवति। इति दशायां युवोरनाकौ इति सूत्रेण यू इत्यस्य स्थाने अन आदेशे अनादेशे नंदी अन णेरनिटि इति आदिगणस्य उदाहरणमस्ति जनार्दनः। जनम अर्दयति इति विग्रहे नंदीग्रही पचादिभ्यो लुनिन्यचः जनार्दनः भगवान श्री कृष्णः अस्ति। अत्र जनम उपपदपूर्वक अर्धि धातोः नंदीग्रही पचादिभ्यो लुनिन्यच इति सूत्रेण ल्यू प्रत्यये अनुबंधलोपे युवोरनाकौ इति यू स्थाने अनादेशे अर्धि इत्यत्र णी अस्ति तो णेर्निटि सूत्रेण पूर्ववत् लोपे जन अम अर्ध अन अर्ध और अन अर्धन अर्धि इकारस्य लोप पश्चात अर्ध अन उपपदमतिंग इति सूत्रेण अमिति जनम इत्यस्य उपपद समासत्वात् रूपम सिद्धम भवति। तृतीयम् उदाहरणमस्ति नन्द्यादिगणस्य लवणः लुनाति इत्यर्थे छेदनार्थकात् लूये छेदने इति धातोः छेदनं नाम कर्तनम्। नंदीग्रही पचादिभ्यो लुनिन्यच इति सूत्रेण ल्यू प्रत्यये अनुबंधलोपे लू यू युवोरनाकौ इति सूत्रेण यू इत्यस्य स्थाने अनादेशे लू अन आर्धधातुकं शेषे इति सूत्रेण यू इत्यस्य आर्धधातुक संज्ञायाम् सार्वधातुकार्धधातुक इति सूत्रेण धातु संबंधी यह उकार अस्ति तस्य ओकार गुण है लो अन इति जाते। अवादेश ग्रह्यादिगणस्य उदाहरणत्रयमस्ति अत्र ग्राही स्थायी मंत्री। तो गृह्णाति इति विग्रहे ग्रह धातोः कर्तृ अर्थे भवति तो ग्रहण कर्ता गृह्णाति इति ग्राही यह ग्रहणं करोति सः। नंदीग्रही पचादिभ्यो लुनिन्यच इति सूत्रेण अणिनि प्रत्यये अनुबंधलोपे अत्र अणिनि मध्ये चुटु द्वारा नकारस्य इकारस्य उपदेश द्वारा तो इन शेष भवति संज्ञा भूत्वा इन शेष भवति। अतः उपधाया इति सूत्रेण णित्वात् उपधा वृद्धौ उपधा अस्ति इकारः तस्य वृद्धि भूत्वा भविष्यति दीर्घ ईकारः तो ग्राहीन इत्यस्य उपधा वृद्धि कर अतः उपधाया
दीर्घ भविष्यति ह्रस्वीकारस्य दीर्घ इकारः एवं द्विवारम् उपधा दीर्घत्र अस्ति। हलङ्ग्यादि द्वारा सुलोपे भविष्यति नैलोपे प्रातिपदिकान्तस्य द्वारा नैलोपकरणेन ग्राही इति रूपं सिद्धं भवति। पुनः णिनि इत्यस्य द्वितीयम् उदाहरणमस्ति यत्र स्थायी तिष्ठति इति अर्थे यः स्थाता अस्ति सः उच्यते स्थायी। ष्ठागति निवृत्तौ इति धातोः धात्वादे सहसः इति सस्य सत्वे और निमित्तापाये नैमित्तिकस्याप्यपायेति ठस्य ठत्वे स्थिति भवति स्था। कारणं यदा नष्टं भवति कार्यमपि नष्टं भवति इति अस्ति निमित्तापाये नैमित्तिकस्याप्यपाये नियमस्य तात्पर्यम्। निमित्तस्य अपाये सति कारणस्य निमित्तं नाम कारणं। तो अत्र कारणभूतं यः सत्वम् अस्ति सः दन्त्यावस्थायाम् आगतः, कारणं नष्टम्, अतः ठत्वमपि नष्टं, ठे अपि ठे रूपेण परिवर्तितः भवति। तो नन्दिग्रही पचादिभ्यो लुडिन् च इति णिनि प्रत्यय अनुबन्धलोपे स्था इन। इदानीम् आतो युक् चिण् कृतो आकारान्त धातु अस्ति युकागम भविष्यति चिण् प्रत्यय परे अथवा कृत प्रत्यय परे। तो कृत प्रत्यय अस्ति यत्र परे इन णिनि प्रत्यय कृत अस्ति, तो इति सूत्रेण युगागम भविष्यति। युगागमे अनुबन्धलोपे यः शेषः भवति। युक् इत्यत्र ककारस्य अलन्त्यं द्वारा संज्ञा उकारस्य उपदेशजनासिक द्वारा संज्ञा भूत्वा तस्य लोपः इति लोपः भवति। एतत् कार्यमस्ति अनुबन्धलोप इत्यस्य। हलङ्ग्याभ्यो दीर्घा सुलोपे नैलोपे प्रातिपदिकान्तस्य द्वारा नैलोपे स्थायी इति रूपं सिद्धम्। ग्रह्यादिगणस्य तृतीयम् उदाहरणमस्ति यत्र मन्त्री। मन्त्रयते इति अर्थे मत्रिगुप्त भाषणे एक धातु अस्ति एकः मत्रिगुप्त भाषणे इत्यस्मात् चौरादिक निजन्तात् धातोः इदितो नुम् धातो इति सूत्रेण नुमागमे अनुबन्धलोपे स्थिति भवति मंत्री। पूर्वं तो इदितो नुम् धातु द्वारा नुमागमे भविष्यति, तो मंत्री शेष है। मंत्री इत्यवस्थायां नन्दिग्रही पचादिभ्यो लुडिन् च द्वारा णिनि प्रत्यय अनुबन्धलोपे मंत्री इन णिनिटि द्वारा णिचलोपे णिचः लोपे अथवा णिलोपे मंत्रीन् भवति शेषः। इदानीं कृतदि समासस्य इति सूत्रेण प्रातिपदिक संज्ञायां सौजस इत्यादिना सूत्रेण सुप्रत्यये अनुबन्धलोपकरणेन मंत्रीन् से अत्रापि पूर्ववत् शौचैति इनन्तस्य पुनः अस्ति पचादिगणस्य उदाहरणं। पचः नाम पाचकः। पचति इत्यर्थे यः पचनं करोति सः पाचकः कर्तृअर्थे भवति। अतः पचादिगणस्य उदाहरणमिदं। पचति इत्यर्थे डुपचस् पाके धातोः डु इत्यस्य आदिरीट् उड्वय द्वारा संज्ञा चकारोत्तरवर्ती अकारस्य पुनः सकारस्य संज्ञा सकारस्य हलन्त्यं द्वारा चकारोत्तरवर्ती अकारस्य उपदेशजनुनासिक द्वारा संज्ञा। तो पच शेषे भवति अनुबन्धलोप पश्चात्। तो अनुबन्धलोपे पच इति जाते नन्दिग्रही पचादिभ्यो लुडिन् च इति सूत्रेण अच् प्रत्यये अनुबन्धलोपे पच और स्वादि कार्यकरणेन प्रातिपदिक संज्ञा भविष्यति सुआगच्छति सस्य ऋतु विसर्गे भूत्वा पचः इति रूपं सिद्धं भविष्यति। एवं अत्र सप्त उदाहरणानि दत्तानि सन्ति। त्रीणि उदाहरणानि क्रमशः नन्दनः जनार्दनः लवणः इत्यत्र नन्द्यादिगणस्य अत्र सर्वत्र ल्यू प्रत्यय अस्ति। ग्राही स्थायी मंत्री इत्यत्र ग्रह्यादिगणस्य अत्र णिनि प्रत्यय अस्ति। पचादिगणस्य पचः इति उदाहरणमस्ति। अस्तु, इदानीम् अग्रे सूत्रं वर्तते इगुपद जाप्री किरः कै। इगुपद जाप्री किरः कः। इगुपद जाप्री किरः एकं पदमस्ति, कः इति द्वितीयं पदमस्ति। कः विधानं करोति, अतः एतत् सूत्रं विधिसूत्रमस्ति।
कस्यापि कार्यस्य विधानं यदि करोति तर्हि तत्सूत्रं विधिसूत्रम् उच्यते। इगुपद जाप्री किरकः इत्यत्र पश्यामः, समासं पश्यामः। इक उपधा यस्य सः इगुपद है। इक उपधा यस्य सः इगुपद है। तो इक नाम ई ऊ रील री, ई ऊ रील री एते चत्वारः यस्य उपधा अस्ति सः इगुपद है भवति। क्री दीर्घ अस्ति। तो इग उपधश्च जाच प्रीच क्रीच इगुपद जाप्री किर, तस्मात् इगुपद जाप्री किरः समाहार द्वंद्व समासे अस्ति। कीदृशे समाहार द्वंद्वे अस्ति? बहुव्रीहि गर्भित समाहार द्वंद्व है। यतो हि पूर्वं बहुव्रीहि अस्ति, यत्र इगु उपधा यस्य सः इगुपदः, और इगुपदश्च जाच प्रीच क्रीच इगुपद जाप्री किर, तस्मात् इगुपद जाप्री किरः समाहार द्वंद्वे एकवचनं भवति। समाहारे नपुंसकत्वेपि ह्रस्वाभावः सौत्रत्वात्। यद्यपि समाहारे नपुंसकत्वं भवति, पुनरपि अत्र ह्रस्वः नास्ति सौत्रत्वात्, सूत्र लिखित कारणात्। एतस्य सूत्रस्य स्पष्टार्थः भविष्यति एभ्यः कः स्यात्। प्री धातोः क्री धातोश्च इति सर्वेभ्यः। क्रमेण साधयामः। क्षिपः क्षिपति इति क्षिपः क्षेपकः, यह क्षेपणम करोति, फेंकने वाला क्षेपक है। क्षिप क्षेपणे धातुः इगुपदत्वात् इगुपद जाप्री किरक इति सूत्रेण कै प्रत्यय अनुबंध लोपे क्षिप अ कै इत्यत्र लशक्व तदिते द्वारा इत्संज्ञा भविष्यति ककारस्य तस्य लोप द्वारा लोपः भूत्वा अशेषः भवति। तो क्षिप ए कै प्रत्यय कित अस्ति तो उपधा गुणस्य निषेधः भविष्यति। तो उपधा गुण प्राप्ति तो अस्ति अत्र पुगंत लघुपदस्य च। क्षिप मध्ये इकार है, लघुपद अस्ति, अतः गुण है प्राप्त है, किंतु कै प्रत्ययस्य कित्वात् किंक्ति चेति सूत्र निषेध है। तो क्षिप अर्थात गुणादिकम न भविष्यति, प्रातिपदिक संज्ञा कारण सुसस्य उत्तरे विसर्गे क्षिपहेति रूपम सिद्धम भवति। बोधति बुध्यते वा इति बुध है अर्थात विद्वान, यह बोधम कारयति। तो बुध अवगमने धातो इगुपद जाप्री किरक इति सूत्रेण कै प्रत्यय अनुबंध लोपे बुध ए कित्वात् अत्रापि पूर्ववत् पुगंत लघुपदस्य च द्वारा प्राप्तस्य गुणस्य निषेधे किंक्ति च द्वारा बुध ए बुध स्वादि कार्य करणेन बुध है। एवमेव कृष्यति इत्यर्थे कृश है दुर्बल है। कृष तनुकरणे इत्यस्मात् धातो इगुपद जाप्री किरक द्वारा कै प्रत्यय अनुबंध लोपे कृष ए अत्रापि कित्वात् गुणाभावे पूर्ववत् प्रातिपदिक संज्ञा स्वादि कार्य करणेन कृशः इति रूपम सिद्धम भविष्यति। सर्वाणि रूपाणि समानानि सन्ति। ज्ञ द्वितीयम् उदाहरणमस्ति ज्ञा धातोः जानाति इति ज्ञः, यह जानाति। ज्ञा अवबोधने इत्यस्मात् धातो इगुपद जाप्री किरक इति सूत्रेण कै प्रत्यय अनुबंध लोपे ज्ञा ए इति जाते। अत्र सूत्रमस्ति आतो लोप इति च, धातु संबंधी आकारस्य लोप है। तो ज्ञा मध्ये आ अस्ति तस्य लोप है, ज्ञ हलंत ज्ञ अज्ञ इत्यस्य प्रातिपदिक संज्ञा करणेन सुसस्य रुत्वे विसर्गे अर्थात स्वादि कार्ये
ज्यः इति रूपं सिद्धं भवति। प्रीणाति इति प्रियः, सर्वे जानन्ति प्रिय इत्यस्य तात्पर्यं। प्रिय तर्पणे कान्तौ च, तर्पणे अर्थे कान्ति अर्थे प्रिय इति प्री धातु अस्ति। इत्यस्मात् धातु इगुपज्ञाप्री किरैके इति कै प्रत्यये अनुबन्धलोपे प्री ए इति शेषः भवति। अत्रापि प्रत्ययस्य कित्वात् ऋकारस्य ए गुणे प्राप्ते किन्तु निषेधे किंति च द्वारा पूर्ववत् अचिष्णु धातु ब्रुवाम दो योर्यंगो द्वारा दीर्घ इकारस्य इयंग आदेशे भवति। इयंग आदेश अनुबन्धलोपश इय शेषे भवति। तो प्र इय प्रिय और कै प्रत्ययस्य ए मिलति इति प्रिय, प्रातिपदिकत्वा स्वादिकार्ये प्रियः इति रूपं सिद्धं भवति। किरति विक्षिपति इति किरः, यह विक्षेपणं करोति, विकिरणं करोति। क्री विक्षेपे इति धातो इगुपज्जाप्री किरैके इत्यादिना सूत्रेण कै प्रत्यये अनुबन्धलोपे क्री ए आर्धातुकं शेषे आर्धातुक संज्ञायां सार्वधातुक आर्धातुको यति ऋकारस्य ए गुणे प्राप्ते, किंतु किंक्ति च द्वारा प्रत्ययस्य कित्वात् निषेधे ऋत इद धातो इति सूत्रेण दीर्घ ऋकारस्य ह्रस्व इकारे रपरत्वे किर अ स्वादिकार्य करणेन किरः इति रूपं सिद्धं भवति। अग्रे सूत्रमस्ति आतश्चोपसर्गे, आतः च उपसर्गे। आतश्च इत्यत्र सत्वश्चतु संधि अस्ति, च उपसर्गे इत्यत्र गुण संधि अस्ति, अकार उकार्य उकार्य गुणः भवति। एतदपि प्रत्ययविधानं करोति तो विधि सूत्रमस्ति। एतस्य सूत्रस्य अर्थे अस्ति, भवन्तः पश्यन्तु, आतश्चोपसर्गे इत्यस्मिन् सूत्रे आत इति पदं धातोर्विशेषणमस्ति। अतः अर्थे भविष्यति आदन्तात् धातुः। विशेषणात् तदन्तस्य उपस्थितिर्भवति, अतः आत इत्यनेन आदन्त धातोः ग्रहणं भवति। चकारस्य वर्तते समुच्चयार्थे, अर्थात उपसर्गे इत्यस्मिन् पदे सति सप्तमी अस्ति। कै प्रत्ययस्य बोधः भवति इति सूत्रेण, पूर्वसूत्रेण। अनेन प्रकारेण आतश्चोपसर्गे इति सूत्रस्य अर्थो भवति आदन्त धातोः कै प्रत्ययः स्यात् उपसर्गे उपपदे। अर्थात पूर्वम यदि उपसर्गे अस्ति और आकारांत धातु अस्ति तो प्रज्ञ उदाहरणे पश्यामः, प्रज्ञ शुक्ल इत्यत्र प्र उपसर्ग पूर्वक जा धातु अस्ति, तो प्र पूर्वम उपसर्गे अस्ति जा इति आकारांत धातु अस्ति, तदा कै प्रत्यय भविष्यति। तो आतश्चोपसर्गे इत्यत्र उदाहरणे पश्यामः प्रज्ञ है, अत्र उक्त प्रयोगे अर्थात प्रज्ञ इत्यत्र प्र उपसर्ग पूर्वका जा धातुः आतश्चोपसर्गे इति सूत्रेण कै प्रत्यये अनुबन्धलोपे प्रज्ञा ए आतोलोप इति चेति सूत्रेण आकारलोपे प्रज्ञा स्वादिकार्यकरणेन प्रज्ञः इति रूपं सिद्धं भवति। एवमेव द्वितीयम् उदाहरणं सुग्लायति इति खिन्नः, यह सम्यक् प्रकारेण ग्लानिं प्राप्नोति अर्थात खिन्नः भवति, सः भवति सुग्लः। तो सु इति उपसर्ग पूर्वकात् ग्लै हर्षक्षये धातु अस्ति। आदैच उपदेशे इति द्वारा आत्वं भवति। कै प्रत्यय विवक्षायाम् अग्रे कै प्रत्यय भविष्यति तो ऐकारस्य आत्वं भविष्यति पूर्वं। कै प्रत्यय कदा भविष्यति, आकारान् धातु भविष्यति तदा एव। तो ऐकारस्य आत्वे सुग्ला इत्यवस्थायां प्रत्यय भविष्यति। कै प्रत्यय आतश्चोपसर्गे इति सूत्रेण कै प्रत्यय अनुबन्धलोपे सुग्ला ए आतोलोप इति चेत् सूत्रेण आकारलोपे सुग्ल अ स्वादिकार्यकरणेन सुग्ल इति रूपं सिद्धं भविष्यति। तावत् भवद्भ्यः सर्वेभ्यः नमो नमः।